नासदीयसूक्तम् न सदासीनो सदासीत्तदानीं नासीद्रजो नो व्योमा परो यत् किमावरीवः कुहुकस्य शर्मन्नम्बः किमासीद् गहनं गभीरं न मृत्युरासीदमृतं न तरहि न रात्र्या अह्न आसीत् प्रकेतः आनीदवातं स्वदया तदेकं तस्माद् धन्यन्न परः किं चनास तमम् आसीत् तमसा गूलहमग्रे प्रकेतं सलिलं सर्वमायिदं तच्छो नाम्भवहि पिहितं यदासीत् पसस्तन् महिना जायतैकं कामस्तदग्रे समवर्ततागी मनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् यदि प्रतीक्षां कवयो मनीषा तिरश्चीनो विततो रश्मिरेषा मदः स्विदासी दुपरिं स्विदासी यत् रेतोदा आसन् महिमानम् आसन् स्वदा अवस्थात् प्रत्यतिः परस्तात् को अद्वा वेदक इह प्रवोचात् कुत आजात कृतम् इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनेनाता को वेदयत् अबभूव इयं विसृष्टियत् आबभूव यदि वा ददे यदि वा न यो अस्याद्यक्षः परमे व्योमंस्तो अङ्गवेद यदि वा न वेद